अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संविधान स्वीकरणस्य 75तमवर्षपूर्तिमवलम्ब्य अद्य संसदे भव्यः कार्यक्रमः आयोजितः स्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः संयुक्तसत्रं सम्बोधयेत्। प्रधानमंत्री नरेंद्र मोदी शीर्ष न्यायालये आयोज्यमाने संविधान दिवस समारोहे सहभागितां समाचरेत्। भारतीय न्यायपालिकायाः वार्षिक प्रतिवेदनं च प्रकाशयेत् असौ। मन्त्रिमण्डलेन राष्ट्रिय प्राकृतिक शस्याभियानम् अभिस्वीकृतम्। पैन 2.0 इत्येतत् अथ अटल इनोवेशन मिशन 2.0 इत्येतत् अभियानद्वयमपि अभिस्वीकृतम्। दिल्ल्याम् अथ एतन्निकटवर्ति क्षेत्रेषु अपि प्रवर्तिते ग्रैब 4 इति प्रतिबन्धादेशे कथञ्चित् शिथिलता। विद्यालयेषु महाविद्यालयेषु अन्तर्जालमाध्यमेन साक्षात् वा उभयप्रकारेण कक्षाः प्रचालयिष्यन्ते। अपि च विदेशवार्तायां डोनाल्ड ट्रम्प इत्येषः 20 वर्षात्मके राष्ट्रपतिनिर्वाचने हस्तक्षेपप्रकरणे विमुक्तः घोषितं गतः। संघीय न्यायालये पञ्जीकृतं प्रकरणं न्यायाधीशेन निराकृतम्। इदानीं वार्ताः विस्तरेण। देशः अद्य संविधान दिवसम् आचरेत्। अत्र संविधान स्वीकृतेः 75तमवर्षस्य पूर्त्यवसरे केन्द्रप्रशासनेन वर्षपर्यन्तं प्रवर्तयिष्यमाणस्य ऐतिहासिकसमारोहस्य उद्घोषणं कृतमस्ति। अद्य प्रभृति समारब्धस्य समारोहस्य ध्येयवाक्यम् अस्माकं संविधानम् अस्माकं स्वाभिमानम् इति उद्घोषितं प्रशासनेन। तावत् अद्य संविधान दिवसावसरे आयोज्यमाने एतस्मिन् विशेषकार्यक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सदनयोः संयुक्तसत्रं सम्बोधयेत्। उपराष्ट्रपतिः जगदीप धनखडवर्यः, प्रधानमन्त्री नरेंद्र मोदी, अन्ये च विशिष्टाः जनाः अत्र सहभागं कुर्युः। एषः कार्यक्रमः संविधानसदनस्य ऐतिहासिके सेंट्रल हॉल इति केन्द्रीयकक्षे आयोज्येत। अत्रावसरे एकस्य स्मारकभूतस्य पणकस्य प्रैषचिटिकायाः च लोकार्पणं करिष्यते। भारते संविधान स्वीकारस्य 75वर्षपूर्तेः महत्वपूर्ण दिवसावसरे प्रधानमन्त्री नरेंद्र मोदी अद्य सर्वोच्च न्यायालयस्य प्राशासनिक भवन परिसरीये सभागारे संविधान दिवस समारोहे सहभागितां कुर्यात्। प्रधानमन्त्री नरेंद्र मोदी तत्र भारतीय न्यायपालिकायाः ऐषमः वार्षिकं प्रतिवेदनमपि प्रकाशयेत्। अत्रावसरे असौ तत्र उपस्थितं जनसमूहमपि सम्बोधयेत्। कार्यक्रमस्य आयोजनं भारतस्य सर्वोच्च न्यायालयेन क्रियमाणम् अस्ति। भारतस्य मुख्य न्यायाधीशः, सर्वोच्च न्यायालयस्य अन्य न्यायाधीशाः अपि एतस्मिन् कार्यक्रमे उपस्थिताः भवेयुः। प्रधानमन्त्री नरेंद्र मोदी नवदिल्ल्याः भारतमण्डपम् इत्यत्र ऐषमः वैश्विक सहकारी सम्मेलनस्य शुभारम्भम् अकरोत्। सहैव 25-2000 संयुक्त राष्ट्र अन्ताराष्ट्रिय सहकारिता वर्षस्य शुभारम्भमपि प्रधानमन्त्री नरेंद्र मोदी कृतवान्। अस्य सम्मेलनस्य विषयः आसीत् सहकारिता उत्कृष्टस्य निर्माणं करोति इति। नवंबर मासस्य 30 दिनाङ्कं यावत् प्रवर्तयिष्यमाणस्य एतस्य सम्मेलनस्य विषयः अस्ति सहकारिता सर्वेभ्यः समृद्धि निर्माणरूपा इति। वैश्विकस्तरे सहकारितायाः शीर्षसङ्घटनस्य संवैश्विक सहकारी सम्मेलनस्य 30 वर्षाणाम् इतिहासे अस्य आयोजनं प्रथमवारं भारते जायमानमस्ति। सम्मेलने भूटान देशस्य प्रधानमन्त्री दाशो शेरिंग तोब्गे इत्येषः अथ फिजी देशस्य उपप्रधानमन्त्री मनोवा कामिका इत्येषः च भागग्रहणं कृतवन्तौ। प्रधानमन्त्री मोदी अत्रावसरे स्मारकप्रैषचिटिकामपि लोकार्पितवान्। अथ सहकारितां भारतस्य जीवनशैलीत्वेन प्रतिपादितवान्।
स्वतन्त्रतायाः आन्दोलने सहकारितायाः भूमिकां स्मरन् असौ उक्तवान् यत् भारते सहकारितायाः विस्तारः तीव्रगत्या जायमानः अस्ति। भारत में सहकारिता ने विचार से आंदोलन, आंदोलन से क्रांति और क्रांति से सशक्तिकरण तक का सफर किया है। साथियों, आज भारत में हम सरकार और सहकार की शक्ति को एक साथ जोड़कर भारत को विकसित बनाने में जुटे हैं। हम सहकार से समृद्धि के मंत्र पर चल रहे हैं। प्रधानमंत्री सहकारी बैंक इत्येतेषां दृढीकरणाय अथ सहकारिता समूहानां सशक्तीकरणाय कृतान् प्रयासान् तत्र उल्लिखितवान्। अथ उक्तवान् यत् सहकारिता संवर्धनाय प्रशासनम् इतोपि पदक्षेपान् शीघ्रमेव आचरेत्। अब हम 2 लाख ऐसे गांवों में मल्टीपर्पज सहकारी समितियों का गठन कर रहे हैं जहां अभी कोई समिति नहीं है। हम मैन्युफैक्चरिंग से लेकर सर्विस सेक्टर में कोऑपरेटिव का विस्तार कर रहे हैं। भारत आज कोऑपरेटिव सेक्टर में दुनिया की सबसे बड़ी ग्रेन स्टोरेज स्कीम पर काम कर रहा है। इस स्कीम को भी हमारे कोऑपरेटिव्स ही एग्जीक्यूट कर रहे हैं। इसके तहत पूरे भारत में ऐसे वेयरहाउस बनाए जा रहे हैं जिसमें किसान अपनी फसल रख सकेंगे। तावत् भूटान देशस्य प्रधानमंत्री दाशो शेरिंग तोब्गे इत्यसौ वैश्विक सहकारी सम्मेलने प्रधानमन्त्रिणं मोदिनम् अग्रजत्वेन संसूचितवान्। प्रधानमन्त्रिणं मोदिनं सम्मिल्य सर्वदा प्रसन्नताम् अनुभवामि इति उक्तवान् असौ। जब भी मैं भारत में आता हूं, मुझे अपने बड़े भाई आदरणीय प्रधानमंत्री मोदी जी से मिलने का मौका मिलता है। मेरे बड़े भाई, आज मैं बहुत खुश हूं। आदरणीय गृह मंत्री श्री अमित शाह जी, आपने मुझे इस महत्वपूर्ण सम्मेलन में भाग लेने के लिए आमंत्रित किया। आपका तहे दिल से धन्यवाद। आपके निमंत्रण की वजह से ही मुझे अपने बड़े भाई से मिलने का अवसर मिला। बहुत शुक्रिया। संसदः शीतकालीनसत्रस्य ह्यः प्रथमं दिनम् आसीत्। तावत् सदनयोः प्रथमे दिने दिवंगत सांसदेभ्यः श्रद्धाञ्जलयः प्रदत्तं गताः। तदनन्तरं सदनयोः कार्याचरणं नवम्बर् मासस्य 27 दिनाङ्कम् अर्थात् बुधवासरं यावत् स्थगितीकृतम्। सत्रात् पूर्वं प्रधानमन्त्री नरेन्द्र मोदी पूर्ववत् द्वयोः सदनयोः स्वस्थ सार्थकचर्चाभ्यः आशां प्रकटितवान्। यद्यपि असौ विपक्षस्य विचारान् आलक्ष्य प्रश्नानपि उत्थापितवान्। असौ उक्तवान् यत् राजनीतिकस्वार्थसाधनाय केषाञ्चन सहयोगेन संसदि कार्यनियन्त्रणपरः प्रयासः प्रवर्तमानः अस्ति, परं तेषां दुष्टलक्ष्यं सफलतां नैव प्राप्नुयात्, यतः जनता तान् दण्डयिष्यति। केन्द्रप्रशासनेन कृषकेभ्यः बृहत्तमः उपहारः प्रदत्तः। राष्ट्रिय प्राकृतिक शस्याभियानं पैन् 2.0 इत्येतत् अथ अटल इनोवेशन मिशन 2.0 इत्येतत् अभियानमपि केन्द्रीय मन्त्रिमण्डलेन तावत् अभिस्वीकृतानि सन्ति। प्रदूषणम् आलक्ष्य CAQM इत्यनेन अर्थात् वायुगुणवत्ता प्रबन्धनायोगेन नूतनः आदेशः प्रकाशितः अस्ति।
दिल्ल्यां राष्ट्रियराजधानीक्षेत्रे च विद्यमानेभ्यः विद्यालयेभ्यः केचन नियमाः परिवर्तिताः अनेन आयोगेन। अनेन कथितं यत् राष्ट्रियराजधानीक्षेत्रीयाः सर्वेपि विद्यालयाः प्रवर्तमाने प्रदूषणकाले हाइब्रिड पद्धत्या अध्ययनाध्यापनं कारयेयुः। अर्थात् प्रदूषणदिनेषु अध्यन्तर्जालम् अथ च साक्षात् उभयथा विद्यालयाः प्रचलेयुः। अभिभावकाः स्वविवेकानुसारं बालान् प्रेषणनिर्णयं कुर्युः। CAQM इत्यायोगस्य एषः आदेशः तत्कालप्रभावेण प्रवर्तितः अस्ति। अयम् आदेशः दिल्ल्यां सह गुरुग्राम, गाजियाबाद, फरीदाबाद, गौतम बुद्धनगर इत्येतेभ्यः जनपदेभ्यः अनिवार्यः अस्ति। शेषजनपदेभ्यः सम्बद्धं राज्यप्रशासनं विचारयेत् इति आयोगेन परामृष्टमस्ति। संयुक्तराज्यामेरिकादेशस्य नवनिर्वाचितः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः 20 वर्षात्मके निर्वाचने हस्तक्षेपप्रकरणे विमुक्तः जातः। विशेषः वकीलेन जैक स्मिथ इत्येतेन गतदिने संघीयन्यायालये ट्रम्प इत्यमुम् आलक्ष्य पञ्जीकृतस्य प्रकरणस्य निराकरणपरं प्रतिवेदनं प्रस्तुतम् आसीत्। वकीलः उक्तवान् यत् संयुक्तराज्यामेरिकादेशस्य न्यायविभागस्य पुरातननीत्यनुगुणं वर्तमानराष्ट्रपतिम् आलक्ष्य पञ्जीकरणं नैव कर्तुं शक्यते। तावत् संयुक्तराज्यामेरिकादेशस्य न्यायाधीशेन डोनाल्ड ट्रम्प इत्यमुं विरुध्य संघीयन्यायालये पञ्जीकृतं प्रकरणं निराकृतम्। खेलवार्तायां सिंगापुरदेशे अनुवर्तमानायां चतुरंग विश्व चैम्पियनशिप इति प्रतियोगितायां भारतस्य डी गुकेशः अथ चीनदेशस्य डिंग लिरेन इत्येषः अद्य द्वितीयक्रमिकां स्पर्धां खेलिष्यतः। इतः पूर्वं गतदिने अर्थात् सोमवासरे प्रथमचक्रे खेलितायां स्पर्धायां डिंग लिरेन इत्येतेन डी गुकेशः पराजितः आसीत्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।